शास्त्रान्तरेषु पाणिनीयप्रभावः तत्र जनुकर्तुः प्रकृतिः इति सूत्रं सिद्धान्तकौमुद्यां कारकप्रकरणे दरीदृश्यते। तत्र अनेन सूत्रेण पंचमी विभक्तिः विधीयते। जायमानस्य हेतुः अपादानसंज्ञा अनेन सूत्रेण विधीयते। ब्रह्मणः प्रजाः प्रजायन्ते इत्युदाहरणम्। तत्र जननं जनिः भावे इन् प्रत्ययः। तत्र मीमांसावार्तिककाराः एवं प्रत्यवतिष्ठन्ते। जनिः इति इक्स्तिपो धातुनिर्देशे इति इकानिर्देशः इति प्रथमः दोषः। तत् जनिकर्तुः इत्यत्र जनेः कर्ता जनिकर्ता इत्यत्र समासः कथं युज्यते इति द्वितीयः दोषः। नाम तत्रापि पाणिनीयस्य प्रभावः एवं वर्तते इति। तर्हि दोषद्वयस्य समाधानम् अस्माभिः वक्तव्यम्। तृतीयः अंशः जनिकर्तुः प्रकृतिः जायमानस्य हेतुः। हेतुशब्देन किं ग्राह्यम्? प्रकृतिः नाम उपादानकारणं वा निमित्तकारणं वा इति तत्र विचारः। तर्हि प्रथमदोषः कथं वारणीयः? इक्स्तिपो धातुनिर्देश इकानिर्देशः खलु भवतु नाम को दोषः? यदि इकानिर्देशश्चेत् गम हन जन खन घसां लोपः किङ्गित्यनङ्गी इति सूत्रेण उपधालोपेन भाव्यम् इति एकः दोषः। तृजकाभ्यां कर्तरीति निषेधः अस्ति खलु, अतः जनेः कर्ता जनिकर्ता इत्यत्र कथं समासः भवति इति द्वितीयः दोषः। अतः एते दोषाः वारणीयाः। अतएव जननं जनिः जनिघसिभ्याम् इन् इति सूत्रेण इन् प्रत्ययान्तः भवति, न तु इक् प्रत्ययान्तः। भवतु यदि इक् प्रत्ययान्तः भवति चेदपि दोषो वार्यते। तत्र शब्दरत्ने नागेशः एवं लिलेख गमेरिट् परस्मैपदेषु गमेः इति निर्देशात् कदाचित् लोपः भवितुं नार्हति। तत्र अन्यः अंशः वृद्धिः। यदि इन् भावे इन् प्रत्ययः खलु तर्हि वृद्ध्या भाव्यं खलु इति। तर्हि अत्र वृद्धिः कुतो न भवति इति चेत् जनिवध्योश्च इति निषेधात् अत वृद्धिः न भवति इति सूत्रविचारः। अत्र प्रकृतिशब्देन किं ग्राह्यम्? उपादानकारणं वा निमित्तकारणं वा इति चेत् काशिकादिषु पुत्रात् प्रमोदो जायते उदाहरणं वर्तते। अतः प्रमोदं प्रति पुत्रः निमित्तकारणं न तु उपादानकारणं। तर्हि प्रकृतिशब्देन किं ग्राह्यमिति चेत् उपादानकारणमेव ग्राह्यम् इति सर्वत्र वर्तन्ते। तर्हि पुत्रात् प्रमोदो जायते उदाहरणस्य का गतिः इति चेत् पुत्रे उपादानत्वम् आरोप्य कथञ्चित् तत् समर्थनीयम् इति तत्र लिखितं वर्तते। तर्हि प्रकृतिशब्देन उपादानस्यैव ग्रहणमित्यत्र किं विनिगमकम् इति चेत् प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् इति शाङ्करभाष्ये प्रकृतिशब्देन उपादानकारणं गृहीतमिति कृत्वा प्रकृतिशब्देन तदेव अत्र स्वीक्रियते इति सिद्धान्तः। अतएव यतो वा इमानि भूतानि जायन्ते इत्यत्रापि पंचमी अनेनैव सूत्रेण कर्तव्या इति लिखितं वर्तते। अयम् एकः विषयः। द्वितीयः विषयः कर्तृकर्मणोः कृती। अनेन सूत्रेण कृद्योगे षष्ठी विहिता। कृष्णस्य कृतिः जगतः कर्ता कृष्णः इत्युदाहरणानि प्रसिद्धानि। तत्र शेखरे एवं झटिति प्रश्नः कृतः, स्तोकं पाकः इत्यत्र षष्ठी कुतो न भवति? यत्र कर्म धात्वर्थे भेदेन अन्वेति तत्रैव षष्ठी प्रवर्तते इति समाहितञ्च। तदनुपदमेव नन्वेवं ददैर्धुक्कस्य मातृभ्यो धायैरामोदमुत्तमम् इत्यत्र षष्ठी कुतो न इति शङ्का प्रदर्शिता। तत्र धायशब्दः कृदन्तः तद्योगे कर्मणि आमोदशब्दात् षष्ठ्याभाव्यं खलु षष्ठी कुतो न दृश्यते इति चेत् नागेशेन समाधानान्तरमुक्तं तदनन्तरं पश्यामः। अत्र
खण्डदेवाचार्याः भाट्टरहस्ये एवं वदन्ति कर्तृकर्मणोः कृति इति सूत्रम् अनित्यम्। अनित्यत्वे किं मानम् इति चेत् तदर्हम्। द्वितीयान्तात् अर्हति इत्यर्थे वति प्रत्ययः विहितः विधिमर्हति विधिवत् पूज्यः। सूत्रे विद्यमानः अर्हशब्दः कृदन्तः नन्दिग्रहपचादिभ्यो लुनिन्यचः इति अच्प्रत्ययान्तः। अतः तद्योगे षष्ठ्या भाव्यं खलु तस्य अर्हमिति निर्देष्टव्ये तदर्हमिति निर्देशाज्ञायते कर्तृकर्मणोः पूर्ति इति सूत्रम् अनित्यम्। अस्तु, अनित्यमिति अङ्गीकुर्मः। अनित्यत्वे फलानि कानि इति आलोचनीयम्। प्रौढमनोरमायाम् उपदेशशब्दः भावघयन्तः आहोस्वित् करणघयन्तः इत्यत्र एवं श्रोश्रूयते पंक्तिः न ह्युपाधेरुपाधिर्भवति इति भाष्यकृता अवहेलनाच्च इति। तत्र अवहेलनशब्दः कृदन्तः तद्योगे षष्ठ्या भाष्यकृतः अवहेलनात् इति वक्तव्यं खलु। भाष्यकृता तृतीया दृश्यते, तस्य समाधानमुक्तम्। अतः शोधकार्यं कथं भवेत् नाम अपाणनीयं भवति इति अन्ते अस्माभिः लिख्यते। अनित्यत्वं प्रतिपादितमिति कृत्वा अनित्यत्वस्य फलानि पूर्वम् अन्वेषणीयानि। अतः तत्र षष्ठ्यभावः एकं फलम् इति। द्वितीयं फलम् आचार्याः इदानीम् उक्तवन्तः अट्कुप्वाङ्नुम्यवायेपि इति। तृतीयं फलं दधैर्दुःखस्य मातृभ्यो धायैरामोदम् इत्यत्र षष्ठ्यभावः इति फलत्रयं लब्धम् भवतु। अतः अङ्गीक्रियते इति चेत् अस्माकं तु परमं प्रमाणं भवति महाभाष्यम्। अतः महाभाष्ये कर्तृकर्मणोः कृति इति सूत्रस्य अनित्यत्वं न प्रतिपादितमिति कृत्वा अनित्यत्वं तु नैव स्वीक्रियते। तत्र पदद्वयं वा समासः वा इत्येवं विचाराः सन्ति। तत्र समर्थविभक्ति का तद्धितेषु सर्वत्रापि समर्थ कस्मात् प्रातिपदिकात् विभक्तिः स्यात् इत्यत्र समर्थनिर्देशः अपेक्षितः वर्तते, सा च शङ्कापि वर्तते। अतः कर्तृकर्मणोः कृति सूत्रस्य अनित्यत्वे फलानि एवम् आगतानि, अतः एवं वक्तुं शक्यते खलु इति चेत् एवं स्वीकर्तुं न शक्यते भाष्यानुक्तत्वात्। तर्हि नागेशमते कथं तत्र दोषः वारणीयः इति चेत् गृहीत्वा। अतः गृहीत्वा इत्यध्याहारः कर्तव्यः। अध्याहृते तु नलोकाव्ययनिष्ठाकलर्थतृणामि सूत्रेण अव्ययोगे षष्ठी निषिद्धा इति कृत्वा तत्र षष्ठी विभक्तिः वार्यते इति एकं समाधानम्। इतोपि विचाराः सन्ति, परन्तु तत्र मा शब्दिका वर्तते। कुतः मा शब्दं कुरु इति वक्तुं सा उद्युक्ता अस्ति इति कृत्वा द्वितीयः विषयः। तृतीयः विषयः सर्वेपि आर्थिकांशाः प्रायः तद्धितेष्वे उपलभ्यन्ते। तत्र अन्यतमः विषयः भवति क्रियाविशेषणानां कर्मत्वं क्लीबता च। तत्र तद्धितेषु प्राग्वहतीयप्रकरणे तत्प्रत्यनुपूर्वमीपलोमकूलमिति सूत्रं वर्तते। द्वितीयान्तात् अर्हति इत्यर्थे ठक् प्रत्ययः विहितः, प्रतीपं वर्तते प्रातीपिकः इति। तत्रैव दीक्षितः झटिति एवं लिखितवान् क्रियाविशेषणत्वात् द्वितीया इति। तस्य आशयः ऋतुधातुः अकर्मकः खलु, अकर्मकत्वात् कथं कर्मणा साकं सम्बन्धः इति प्रश्ने क्रियाविशेषणत्वात् द्वितीया इति लिखितवान्। अतः क्रियाविशेषणानां कर्मत्वम् इत्यस्य पाणिनिमहर्षेः सम्मतिः अस्ति इति ज्ञायते। कुतः इत्युक्ते अयं विचारः सर्वत्र पाणिनीये एकत्र नोपलभ्यते। इयं परिभाषा वा अनुशासनं वा इत्यत्र प्रमाणं नोपलभ्यते। परिभाषा इति श्रीरदेवकृतपरिभाषावृत्तौ उपलभ्यते, अनुशासनमिति बच्छाजा व्याख्याने उपलभ्यते, परन्तु कर्तुरीप्सितं कर्म इति सूत्रस्यैव अनुवादः इति एकत्र उपलभ्यते। तर्हि अयं न्यायः कुत्र प्रवर्तते? क्रियाविशेषणानां कर्मत्वं क्लीबता च इति वचनं कुत्र प्रवर्तते? नाम संशयबीजं किम् इति चेत् ऊर्ध्वधातोः अकर्मकत्वात् कथं कर्मणा साकं सम्बन्धः इति प्रश्नकरणेन अयं न्यायः सकर्मकधातुस्थले एव प्रवर्तते इति वक्तव्यं, न तु अकर्मकधातुस्थले इति। यदि एवं स्वीकुर्मश्चेत् कश्चन भाष्यविरोधः। तत्र हतशायिकाः शय्यन्ते इति उदाहरणं वर्तते सार्वधातिके यकु इति सूत्रे भाष्ये।
हतानां शयनानि यादृशानि तत्सदृशानि क्रियन्ते देवदत्तादिभिः इति वर्तते। तत्र उद्योते शयनं शायिका क्रियाविशेषणत्वात् जस् इति लिखितवान् उद्योतकारः। उद्योतग्रन्थं विना अन्ये सर्वेपि व्याख्यातारः शयनं शायिका क्रियाविशेषणत्वात् जस् इति लिखितवन्तः। कथमत्र अर्थभेदः इति चेत् तर्हि अर्थभेदः एवम् उपवर्णनीयः। प्राचीनमते सकर्मक अकर्मक धातु विभागमन्तरा धातु सामान्ये इदं वचनं प्रवर्तते। नागेशमते तु सकर्मकेभ्यः धातुभ्य एव इदं वचनं प्रवर्तते इति नियमः अस्ति। अत एव क्रियाविशेषणत्वात् द्वितीया बहुवचनमिति। परन्तु नागेश नागेश शिष्ययोः मध्येपि नास्ति ऐकमत्यं। कलाव्याख्याने क्रियाविशेषणत्वात् जस् इत्येव लिखति। अयम् एकः विषयः। तत्र मध्ये अवान्तरपूर्वपक्षी एवं पृच्छति, भोः हतशायिकाः शय्यन्ते इति प्रयोगः अपप्रयोगः, तं स्वीकृत्य तत्र प्रथमा वा द्वितीया वा इति विचारः अयुक्तः खलु इति। कथं तस्य अयुक्तता इति चेत् अयं भावे प्रयोगः। कर्मणि प्रयोगे तिङ्गा अनूद्यमाना क्रिया सत्वभूता भवति, लिङ्गसङ्ख्यान्वययोग्यता भवति। भावे पुनः तिङ्गा अनूद्यमाना क्रिया असत्वभूता भवति इति कृत्वा कथं तत्र हतशायिका शय्यते इत्येव खलु वक्तव्यं, हतशायिका शय्यन्ते इति प्रयोगः कथम् इति चेत् अस्य प्रश्नस्य समाधानं भूषणे कौण्डभट्टः लिखितवान्। अत एव भाष्यकार प्रयोगात् कदाचित् भावे बहुवचनं भवत्येव इति। तत्र खण्डदेवः कथं लिखति, अत्र उभ सर्वतसोः कार्या धिगुपर्यादिषु त्रिषु द्वितीयां रेडितान्तेषु ततोऽन्यत्रापि दृश्यते इति कारिका सुप्रसिद्धा अस्माकं सिद्धान्तकौमुद्यां वर्तते। ततो अन्यत्रापि दृश्यते इति श्लोक चतुर्थपादेन क्रियाविशेषणेभ्यः द्वितीया विधीयते। ततः प्रतिपदोक्तेभ्यः अन्येभ्यः सर्वेभ्यः शब्देभ्यः द्वितीया विभक्तिः भवति इति तन्मते एतावद्मात्रमेव वर्तते। व्युत्पत्तिवादे तावत् आतिदेशिकी परिभाषा, स्तोकं पचति मृदु पचति इत्यादि द्वितीया सम्पादनार्थम् एषा परिभाषा आतिदेशिकी परिभाषा। वस्तुतः सूक्ष्मदृष्ट्या परिशील्यमाने समेषां दार्शनिकानां मते अयं न्यायः वर्तते, परन्तु विशिष्य शाब्दिकानां मते किं फलम्, क्रियाविशेषणानां कर्मत्वम् इत्यङ्गीकारे किं फलमिति चेत् अस्य प्रश्नस्य समाधानं लघुशब्देन्दुशेखरे ओस्सुपीति सूत्रे वर्तते। सकृल्वौ क्रियाविशेषणत्वात् यण् इत्यस्ति। सकृल्लुनीति इत्यर्थे सकृल्वौ। येरनेकाचो संयोगपूर्वस्य इति सूत्रं वर्तते, ओस्सुपीति सूत्रं वर्तते। आभ्यां सूत्राभ्यां यणादेशः विहितः, परन्तु अयं यणादेशः न सार्वत्रिकः, गतिकारकेतरपूर्वपदस्य यण्णेष्यते इति वार्तिकसत्वात्। एवं स्थिते सकृल्वौ इत्यत्र सकृदिति नैव गतिः नापि कारकं, कथं तत्र यणादेशः भवितुमर्हति इति चेत् अतः क्रियाविशेषणानां वचन अङ्गीकारस्य इदमेव अपूर्वं फलं। सकृदिति क्रियाविशेषणं भवति, अतः वचनाङ्गीकारे इदम् अपूर्वं प्रयोजनं भवति इति एकं प्रयोजनं भवितुमर्हति। एतादृशं शाब्दिकमते समेषां मते इदं वचनं वर्तते तद् वदामि। तर्हि कर्तुरीप्सितं कर्म सूत्रेण धात्वरदावच्छेद फलशालित्वं कर्मत्वम्। उदाहरणं तण्डुलं पचति, तत्र धात्वरदावच्छेद फलशालित्वात् कर्मत्वम् अस्ति इति कृत्वा तत्प्रयुक्ता द्वितीया वर्तते। एवं स्थिते स्तोकं पचति मृदु पचति इत्यस्ति, तत्र धात्वरदावच्छेद फलं नास्ति, अतः तत्र कथं कर्मत्वप्रयुक्ता द्वितीया प्रवर्तते इत्याशंकायां तत्र द्वितीया सम्पादनार्थम् इदं वचनमारब्धं क्रियाविशेषणानां कर्मत्वं क्लीबता च इति। इतोपि विभक्तो लक्षणा तत्रापि शास्त्रान्तरे वर्तते। घटं जानाति इत्यत्र कथं द्वितीया भवति इति विचारः। जानाति
इच्छति यतते एते त्रयः सविषयकधातवः व्यापारमात्रबोधकाः फलं कदापि नैव बोधयन्ति इति सिद्धान्तः। तर्हि तत्र घटशब्दात् कथं द्वितीया प्रवर्तते इत्याशङ्कायां भट्टाचार्याः व्युत्पत्तिवादे द्वितीयायाः विषयत्वे आख्यातस्य आश्रयत्वे लक्षणा इत्युक्तवन्तः। अतः सुविभक्तो लक्षणा अस्ति तेषां मतमस्ति। अत्र खण्डदेवाचार्याः कथं लिखन्ति इति चेत् अत्र लक्षणाश्रयणं युज्यते वा न वा समाधानद्वयं वदन्ति युज्यते इति न युज्यते इति। युज्यते इत्यत्र किं प्रमाणं? तत्र महाभाष्यमेव परमप्रमाणत्वेन सूचितवन्तः। सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङ्गां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति। तत्र द्वेकयोर्द्विवचनैकवचने इत्यादीनि सूत्राणि नियमार्थानि इति स्थितिः वर्तते। कुतः लोके पादाः मे सुकुमाराः अक्षीणी मे प्रदर्शनीयानि इति प्रयोगः श्रूयन्ते। ते च प्रयोगाः असाधवः। कुतः पादगतद्वित्वमादाय पादौ मे सुकुमारौ अक्षिणी मे प्रदर्शनीये इत्येव प्रयोक्तव्यं खलु। लोके यथेच्छं तेषां प्रयोगः भवति। अतः तेषां साधुत्व सम्पादनार्थं द्वेकयोर्द्विवचनैकवचने इत्यादीनि सूत्राणि नियमार्थानि इति अस्माकं शाब्दिक सिद्धान्तः। तत्र खण्डदेवः किं ब्रवीति? एतदर्थमनावश्यकं पादाः मे सुकुमाराः अक्षीणी मे प्रदर्शनीयानि इत्यप्रयोगाः समीचीनाः। जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रमस्ति खलु। अतः तेपि साधवः एव। तत्प्रसंगे अयं विचारः वर्तते। अत्र लक्षणाश्रयणं विभक्तो लक्षणाश्रयणं युज्यते वा न वा इत्युक्ते सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङ्गां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा। नाम शास्त्रेण ये अर्थाः बोधिताः कर्तृत्वं कर्मत्वं करणत्वं संप्रदानत्वं अपादानत्वं तत्र लक्षणाश्रयणं न युज्यते। शास्त्रेण ये अर्थाः न बोधिताः प्रतियोगित्वं अनियोगित्वं विषयत्वं विषयत्वं तत्र लक्षणाश्रयणं स्वीकर्तुं शक्यते इति वदन् श्वासयम् एवं प्रकटितवान् वस्तुतस्तु नात्र लक्षणा। अत्र तावतु लक्षणा स्वीकर्तव्या इत्यत्र परमं प्रमाणं महाभाष्यमेव प्रदर्शितवान्। वस्तुतस्तु नात्र लक्षणा इत्यत्रापि महाभाष्यमेव प्रदर्शयति, पाणिनीयं प्रदर्शयति। प्रथमम् उदाहरणं व्यत्ययो बहुलं। व्यत्ययः नाम उल्लङ्घ्यगमनम्। एकस्याः विभक्तेः स्थाने अन्यस्याः विभक्तेः स्थानं। ऋजवः सन्तु पन्थाः। ऋजवः इति बहुवचनं, पन्थानः इति प्रयोक्तव्यसः स्थाने सु आदेशः प्रोक्तः। यदि विभक्तो लक्षणा स्यात् इदमनावश्यकम् इति बहूनि उदाहरणानि। इतोपि कर्तृकर्मणोः कृति इत्येव प्रदर्शितम्। अनेन सूत्रेण कुर्द्योगे कर्तरि कर्मणि षष्ठी विधीयते। इदं सूत्रं मास्तु, सामान्यसूत्रमे भवतु। तत्रैव लक्षणया कर्तरि कर्मणि च षष्ठी विभक्तिः सिद्ध्यति खलु। एवं सिद्धे सति विभक्तो लक्षणाश्रयणं कर्तुं न युज्यते। अतः घटं जानाति इत्यत्र कर्मत्व संपादनार्थं विभक्तो लक्षणाश्रयणं कर्तुं न शक्यते इति। इतोपि षष्ठ्यतसर्ध प्रत्ययेन येनपा द्वितीया इति सूत्रे प्रत्ययग्रहणं नास्ति। प्रत्ययग्रहणाभावेपि यथा प्रत्ययस्य ग्रहणं भवति तद्वदेव षष्ठ्यतसुचु इत्येव सूत्रयितुं शक्यते। एवं दिवः कर्म च तत्र चग्रहणं किमर्थमिति चेत् संज्ञयोः समावेशार्थं। तत्र संज्ञयोः वा कार्ययोः वा इत्येवं रूपेण बहवः विचाराः वर्तन्ते। एवम् आनन्दमयाधिकरणे तत्र विकारार्थे मयट् वा प्राचुर्यार्थे मयट् वा इत्यत्र षट् सूत्राणि प्रस्तुतानि व्याख्याने। अप्पयदीक्षितेन्द्रः न्यायरक्षामणि ग्रन्थे षट् सूत्राणि प्रस्तुतानि। अतः एतेषु विषयेषु यदि शोधनं भवेत् समीचीनं भवति इति मे मतिः। इतोपि भूषणसारे अभेदैकत्वसंख्यानिर्णयः वर्तते। दर्शनान्तरे कुत्रापि नोपलभ्यते। केवलं साहित्यशास्त्रे रसगंगाधरे तस्य प्रस्तावः वर्तते। उक्तञ्च वाक्यपदीयकृता यथौषधिरसाः सर्वे मधुन्याहितशक्तयः अविभागेन वर्तन्ते संख्या तां तादृशीं विदुः इति। नाम अभेदैकत्व संख्या नैयायिकानां मते नास्ति, मीमांसकानां मते नास्ति, केवलम् अलङ्कारशास्त्रे वर्तते। एवञ्च
तत्र अभेदैकत्वसङ्ख्या कुतः स्वीकर्तव्या इति चेत् राज्ञः पुरुषः इति वाक्यं वर्तते इति समासः वर्तते। राज्ञः पुरुषः इत्यत्र विभक्तिश्रवणमस्ति, परन्तु समासे सति राजपुरुषः इत्यत्र उपसर्जनपदार्थे सङ्ख्याभानं नास्ति। तत्र सङ्ख्याभानं कुतो नास्ति? तत्र विभक्तिः लुप्तः। तर्हि सर्वथा न भवति इति वक्तुं न शक्यते। कुतः? प्रातिपदिकं सत्वं भवति, अतः अवश्यं संख्यायोगेन भाव्यम्। अतः तत्र का संख्या भासते इति आशंकायां सैव संख्या अभेदैकत्व संख्या इत्युक्ते विगलित संख्या इति व्यवहारः। सर्वेभ्यः नमस्कारान् समर्प्य।